सर्वन्दयते वेद पुष्पवान् प्रजावान् दशमान् भवति चन्द्रमा वा अवां पुष्पं पुष्पवान् प्रजावान् दशमान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति अग्निर्वा अपामायतना आयतनवान् भवति यो अग्निरायतनं वेद आपो वा अग्निरायतना एवं वेद योपामायतनं वेद आयतनवान् भवति वायुर्वा अपामायतनो आयतनवान् भवति यो वायोरायतनं वेद आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति असौ वै तपन्नपामायतनो आयतनवान् भवति यो मुष्यतपद आयतनं वेद आयतनवान् भवति आपो वा अमुष्यतपद आयतनो आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति चन्द्रमा वा अपामायतनम् आयतनवान् भवति यच्चन्द्रमस आयतनं वेद आयतनवान् भवति आपो वै चन्द्रमस आयतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति नक्षत्राणि वा अपामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनं वेद आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति पद्यन्यो वा अपामायतनम् आयतनवान् भवति यः पर्जन्यस्यायतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति नो अव्यदादजे निजोदादस्य वर्गे सदनो देवीरविद्ययापो भवन्तु भीतये शैवरविश्वबन्धुनः अदादर्शपं नमासौर्याख्यास्यामः प्रातरग्निहोत्रं मुक्त्वा अन्यमामेयं गृणीयात् अग्ने दन्वा ददाति नगदस्योऽग्निमग्निं वर्धयति आज्यं वरुजमीशानं वरोरम्बरस्कृतं परमेकाग्रदम् அண்ணா